वीरः हनूमान् राक्षसैः सह युद्धम्। अशोकवनात् आगताभिः स्त्रीभिः यत् उक्तं तत् श्रुतवतः रावणस्य कोपः प्रसिद्धः। एताः राक्षस्यः बलशालिन्यः एव, एतासु एव भीतिं जनितवान् सः कपिः कीदृशः स्यात्, अपूर्वः एषः कपिः मया द्रष्टव्यः इति आलोचितवान् सः। अतः सः बलयुक्तान् शूरान् राक्षसान् आहूय आज्ञापितवान् यत् अशोकवनस्य नाशस्य हेतुः सः कपिः अत्र सजीवम् आनेतव्यः इति। राक्षसाः आयुधानि स्वीकृत्य हनूमतः ग्रहणार्थम् अशोकवनं प्रति प्रस्थितवन्तः। द्वारतोरणस्य उपरि उपविष्टवन्तं हनूमन्तं ते दूरात् एव दृष्टवन्तः। महाकपिः एव एषः इति वदन्तः ते तस्य ग्रहणार्थम् अग्रे धावितवन्तः। भीमकायः हनूमान् पुच्छेन तान् सर्वान् प्रहृत्य अधः पातितवान्। भुजेन तान् मर्दयन् अट्टहासं कृतवान्। तस्य भीतिजनकः ध्वनिः तत्र सर्वत्र प्रसृतः। किं प्रवृत्तम् इति अजानन्तः सर्वे राक्षसाः भीतिं प्राप्तवन्तः। हनुमान् उग्रया दृष्ट्या राक्षसान् पश्यन् गर्जनेन राक्षसेषु भीतिम् उत्पादयन् श्रीरामः जयतु, लक्ष्मणार्यः जयतु, रामसखः सुग्रीवः जयतु इति जयघोषं कृत्वा उक्तवान्। कोसलेन्द्रस्य महाराजस्य दशरथपुत्रस्य श्रीरामस्य पादसेवकः वायुपुत्रः हनूमान् अस्मि अहम्। वृक्षशिलातोरणादीनि एव मम आयुधानि। रावणस्य दर्पस्य भञ्जनार्थम् अत्र आगतवान् अस्मि। राक्षसेषु पश्यत्सु लङ्काम् उद्ध्वंसतां कृत्वा सीतादेवीं नमस्कृत्य रावणस्य पुरतः स्थास्यामि। रावणस्य यदि धैर्यं स्यात् तर्हि सः स्वयं मम पुरतः आगमिष्यत्। युद्धं परित्यज्य गत्वा तं भीरुम् अत्र आगन्तुं सूचयन्तु, अथवा मरणार्थं सिद्धा भवन्तु इति। हनूमतः वचनं श्रुत्वा राक्षसाः नितरां भीताः, तथापि राजाज्ञाम् उल्लङ्घयितुम् अशक्नुवन्तः ते धैर्यं मेलयित्वा उक्तवन्तः, अये उन्मत्तवानर, अलं प्रलपनेन यमसदनस्य मार्गं प्रदर्शयिष्यामः वयम् इति। अनन्तरं ते हनूमन्तम् उद्दिश्य विविधानि आयुधानि क्षिप्तवन्तः। हनूमान् शरीरम् एकवारं बलेन विधूय रोमाणि इव आयुधानि अपसार्य पार्श्वे स्थितम् अयोमयं परिघम् उन्नीय राक्षसान् मारितवान्। अनन्तरं यथापूर्वं समीपस्थं द्वारतोरणम् आरुह्य उपविष्टवान्। सजीवं पलायितवन्तः द्वित्राः राक्षसाः रावणसमीपं गत्वा प्रवृत्तं सर्वं निवेद्य मौनं शिरः अवनमय्य स्थितवन्तः। रावणस्य कोपः प्रवृद्धः। सः प्रहस्तपुत्रं महावीरं जम्बुमालिं सैनिकैः सह युद्धार्थं प्रेषितवान्। अत्रान्तरे हनूमतः दृष्टिः समीपस्थस्य चैत्यप्रासादस्य उपरि पतिता। सः झटिति उत्प्लुत्य तस्य चैत्यप्रासादस्य समीपं गत्वा मुष्टिप्रहारेण पातयित्वा पादाभ्यां मर्दनं कुर्वन् सिंहनादं कृतवान्। प्रासादरक्षकाः राक्षसाः विविधैः आयुधैः तं प्रहृतवन्तः। हनूमान् एकं स्तम्भम् उन्नीय परितः भ्रामयित्वा तान् राक्षसान् प्रहृतवान्। ते सर्वे राक्षसाः प्राणान् त्यक्तवन्तः। एतावता प्रहस्तपुत्रः जम्बुमालिः धनुर्बाणादीन् गृहीत्वा गर्दभैः उपमाने रथे उपविश्य वीरगर्जनं कुर्वन् हनूमन्तम् उद्दिश्य बाणप्रयोगं कुर्वन् अग्रे आगतवान्। प्रहस्तपुत्रस्य दर्शनतः हनूमतः उत्साहः द्विगुणितः जातः। स्तम्भम् इतस्ततः चालयन्
प्रहस्तपुत्रेण प्रयुज्यमानान् बाणान् लीलया निवारयन् पुनरपि द्वारतोरणस्य उपरि उपविष्टवान् हनुमान्। आगच्छतः शत्रोः बाणप्रहारम् अपि उपेक्ष्य द्वारतोरणस्य उपरि उपविष्टवतः हनूमतः व्यवहारेण प्रहस्तपुत्रस्य कोपः प्रवृद्धः। सः शरवर्षणम् एव कृतवान्। हनूमान् स्तम्भं पार्श्वे स्थित्वा एकां महतीं शिलाम् उन्नीय जम्बुमालिम् उद्दिश्य क्षिप्तवान्। जम्बुमालिः गदासदृशेन बाणेन तां शिलाम् अधः पातितवान्। तथैव हनुमता वेगेन क्षिप्तं सालवृक्षम् अपि अधः पातितवान् सः। तदीयाः बहवः बाणाः हनूमन्तं बहुधा अपीडयन्। एतेन हनूमान् उग्ररूपं प्राप्य परिघम् उन्नीय वेगेन परिभ्राम्य जम्बुमालेः उपरि क्षिप्तवान्। हनूमतः प्रहारात् जम्बुमालिः प्राणान् अत्यजत्। तदीयः रथः अपि भग्नः, रथवाहकाः गर्दभाः अपि मृताः। जम्बुमालेः मरणं श्रुतवतः रावणस्य नेत्राभ्यां क्रोधस्फुलिङ्गाः निर्गताः। सः अग्निसमानान् 7 मन्त्रिकुमारान् युद्धार्थं प्रेषितवान्। 7 मन्त्रिकुमाराः अपि शौर्येण असमानाः एव। ते रथान् आरुह्य महता उत्साहेन हनूमतः समीपं गतवन्तः। अशोकवनद्वारस्य समीपम् आगत्य हनूमतः उपरि बाणवर्षणं कृतवन्तः। शत्रुप्रमुखाणां संख्याबाहुल्यं जानन् हनूमान् झटिति आकाशं प्रति उत्प्लुत्य शत्रुप्रहारात् आत्मानं रक्षन् युद्धम् आरब्धवान्। विद्युद्वेगेन सञ्चरन् सः घोरगर्जनं कृतवान्। अनन्तरम् एकं पादप्रहारेण मारयित्वा अपरं मुष्टिप्रहारेण यमसदनं प्रेषितवान्। अन्यं शिलापातेन मारयित्वा अपरं वृक्षेण शिरसि ताडितवान्। एवं 7 मन्त्रिकुमाराः अपि अल्पेन एव कालेन मारिताः तेन। अस्मिन् युद्धे असङ्ख्याः राक्षसवीराः अपि मृताः। युद्धं समाप्य तृप्त्या निश्वसन् हनूमान् इतः परं कः युद्धार्थम् आगच्छेत् इति प्रतीक्षमाणः द्वारतोरणस्य उपरि उपविष्टवान्। वीराधिवीराः मन्त्रिकुमाराः अपि मृताः इति वार्तां श्रुतवतः रावणस्य हृदये अपि भीतिः उत्पन्ना। तथापि सः क्षणाभ्यन्तरे एव धैर्यं प्राप्य सेनानायकान् विरूपाक्ष, यूपाक्ष, दुर्धर, प्रघस, भावकर्णान् दृष्टवान्। रावणस्य इङ्गितं जानन्तः ते झटिति उत्थितवन्तः। भवन्तः एतत्क्षणे एव गजसेनया रथसेनया च सह गत्वा तं कपिं निगृह्णन्तु। सः मायावी स्यात् अपि, अतः तस्य व्यवहारेण वञ्चिताः मा भवन्तु। एषः सामान्यः कपिः न इति एतावता एव सिद्धम्। एषः कपिः एव न स्यात् वा इति सन्देहः मम। इन्द्रेण प्रेषितः कश्चित् कपिरूपेण आगतः स्यात्। यतः कपिप्रमुखाणां वाली, सुग्रीव, नील, द्विविध, जाम्बवत् प्रभृतीनां वानरवीराणां सामर्थ्यम् अहं जानामि। तेषां सामर्थ्यस्य अपेक्षया एतस्य सामर्थ्यम् अत्यधिकं दृश्यते। अतः समग्रां शक्तिं विनियुज्य युद्धं कुर्वन्तु। आत्मरक्षणविषये अपि विशेषावधानं भवतु इति आदिष्टवान् रावणः। राजाज्ञां शिरसा वहन्तः सेनानायकाः विविधानि आयुधानि स्वीकृत्य रथम् आरुह्य अश्वसेनया गजसेनया च सह हनूमत्समीपम् आगतवन्तः। परितः आक्रम्य सर्वाभ्यः दिग्भ्यः हनूमन्तम् उद्दिश्य बाणान् प्रयुक्तवन्तः। एतत् दृष्ट्वा हनूमान् झटिति आकाशम् आश्रित्य आत्मनः रक्षणं कुर्वन् महाकारं प्राप्य दुर्धरस्य उपरि पतितवान्। दुर्धरस्य रथः भग्नः। रथे उपविष्टः दुर्धरः तत्रैव प्राणान् अत्यजत्।
तस्याश्वाः अपि मृताः। अनन्तरं हनुमान् महान्तम् एकं वृक्षम् उत्पाट्य तेन विरूपाक्षं यूपाक्षं च बलात् प्रहृतवान्। आर्तनादं कुर्वन्तौ तौ प्राणान् त्यक्तवन्तौ। एतद् दृष्ट्वा कुपितौ प्रघसबाणकर्णौ घोरं युद्धं कर्तुम् उद्युक्तौ। तदा हनुमान् एकं पर्वतम् उत्पाट्य आनीय तयोः उपरि पातितवान्। पर्वतस्य अधः स्थितौ तौ गतप्राणौ जातौ। महती राक्षससेना अपि नष्टा। पञ्चसेनानायकाः अपि मृताः इति वार्तां श्रुत्वा दिग्भ्रान्तः रावणः स्वपुत्रम् अक्षकुमारं विशेषदृष्ट्या दृष्टवान्। युद्धप्रियः अक्षकुमारः पितुः दृष्टिसङ्केतम् एव आज्ञां मन्यमानः झटिति उत्थितवान्। सुवर्णरथम् आरुह्य हनूमत्समीपं गतवान्। तदीयः रथः आयुधेन पूर्णः अस्ति। रथवाहकाः 8 अश्वाः तु भूमिम् अस्पृशन्तः इव गच्छन्ति। अक्षकुमारः दूरात् एव हनूमन्तं दृष्ट्वा सन्तुष्टः। योग्यः प्रबलः प्रतिस्पर्धी सम्मुखे अस्ति इति। अक्षकुमारस्य दर्शनतः हनूमतः उत्साहः अपि द्विगुणितः जातः। तयोः घोरं युद्धम् आरब्धम्। अक्षकुमारः यथा यथा बाणप्रयोगं करोति तथा तथा हनूमतः उत्साहः अपि वर्धते। अक्षकुमारस्य बाणप्रयोगतः आत्मानं रक्षन् हनूमान् आकाशं प्रति उत्प्लुतवान्। अक्षकुमारः अपि रथेन आकाशे स्थितवान्। निरन्तरं बाणवर्षम् आरब्धवान् च। अहो, मम शत्रुः युद्धे समर्थः अस्ति। बाल्ये एव बहूनि तन्त्राणि जानाति। असामान्यः एषः। इदानीम् एव यदि न मार्येत तर्हि एषः लोककण्टकं भवेत्। अतः एतस्य मारणार्थं योग्यः उपायः चिन्तनीयः इति आलोचितवान् हनूमान्। युद्धं तु यथा पूर्वम् अनुवर्तते एव। हनूमान् चातुर्येण अक्षकुमारस्य समीपं गत्वा तं रथात् भूमिं प्रति आकृष्टवान्। अनन्तरं बाहू प्रसार्य तदीयं पादौ दृढं गृहीत्वा आकाशे वेगेन भ्रामयन् भूमौ घट्टितवान्। एतेन अक्षकुमारः गतप्राणः जातः। प्रियपुत्रस्य अक्षकुमारस्य घोरं मरणं श्रुत्वा रावणः क्षणकालं स्तब्धः। दुःखप्रदर्शनार्थं चिन्तनार्थं वा एषः न समयः इति आलोच्य सः इन्द्रजितं पश्यन् उक्तवान्। पुत्र वीराग्रेसर, श्रुतं खलु तस्य वानरस्य प्राबल्यं। जम्बुमालिः, मन्त्रिपुत्राः, पञ्चसेनानायकाः, भवतः अनुजः अक्षकुमारः, अपराः सेना चापि नाशिताः तेन। अतः एषः वानरः न सामान्यः इति तु सुस्पष्टम्। अतः एतस्य सामर्थ्यातिशयं मनसि स्थापयित्वा युद्धं करणीयं भवता। युद्धे भवान् देवेन्द्रम् अपि जितवान्। भवत्समानः सामर्थ्यशाली अन्यः नास्ति लोके। सैन्ये विश्वासम् अकृत्वा बाहुबले विश्वस्य युद्धं करोतु। तं दुष्टं बद्ध्वा आनयतु च इति। इन्द्रजित् पितरं प्रदक्षिणीकृत्य नमस्कृत्य तदीयम् अनुज्ञां प्राप्य रथम् आरुह्य युद्धार्थं प्रस्थितवान्। इन्द्रजित् यदा निरन्तरबाणप्रयोगम् आरब्धवान् तदा हनूमान् आकाशम् आश्रित्य आत्मानं रक्षितवान्। आत्मना प्रयुक्तानि सर्वाणि अस्त्राणि व्यर्थानि जातानि इति ज्ञातवतः इन्द्रजितः क्रोधः नितरां प्रवृद्धः। इन्द्रजित् येषाम् अस्त्राणां प्रयोगं करोति तानि अस्त्राणि हनूमन्तं किञ्चिदपि न पीडयन्ति। अतः इन्द्रजित् सम्यक् ज्ञातवान् यत् एतस्य मारणं सर्वथा असाध्यम् इति। एषः वानरजातौ जातः चेदपि शौर्येण मानवान् राक्षसान् च अतिशेते। इन्द्रादीन् एव जितवान् इति मम ख्यातिः अस्ति। किन्तु किम् एतया कीर्त्या?
एतं मारयितुं किं मूर्छितं कर्तुम् अपि क्लेशः एव। मम पौरुषस्य परीक्षाकालः एषः इति आलोचितवान् सः। द्विगुणितेन क्रोधेन निरन्तरं बाणवर्षणम् आरब्धवान् च। युद्धमर्मज्ञस्य एतस्य हनूमतः मारणं न सुकरम् इति ज्ञातवान् सः। सामान्येन अस्त्रेण एतस्य निग्रहणम् असाध्यम् इति आलोच्य सः ब्रह्मास्त्रं प्रयुक्तवान्। तेन च अस्त्रेण हनूमान् बद्धः अभवत्। एवम् अस्त्रेण बद्धः हनूमान् भूमौ अपतत्। हनूमतः पतनं दृष्ट्वा राक्षसाः महान्तं सन्तोषम् अनुभूतवन्तः। ब्रह्मास्त्रेण बद्धः एषः हस्तौ पादौ वा चालयितुं न शक्नोति, अतः अस्मान् ताडयितुं मारयितुं वा न अर्हति इति आलोच्य ते धैर्येण अग्रे गत्वा दृढाभिः रज्जुभिः हनूमन्तं बद्धवन्तः। किमपि अस्त्रं भवन्तं बन्धुं न अर्हति इति ब्रह्मणा वरः दत्तः आसीत्। स च वरः स्मृतः हनूमता। तावता ब्रह्मास्त्रबन्धनम् अपि शिथिलं जातम्। ब्रह्मास्त्रेण विमुक्तः हनूमान् क्षणमात्रेण रज्जुबन्धनं छेत्तुम् अर्हति, तथापि सः तादृशं कार्यं न कृतवान्। बद्धं माम् एते रावणसमीपं नेष्यन्ति एव। रावणः मया प्रत्यक्षं द्रष्टव्यः, तेन सह वार्तालापः अपि करणीयः। तदर्थं एषः सुसमयः इति आलोच्य सः रज्जुच्छेदनप्रयत्नं न कृतवान्। हनूमान् ब्रह्मास्त्रात् मुक्तः अस्ति इति न जानन्ति राक्षसाः। ते हनूमन्तं दण्डेन ताडयन्तः, तर्जयन्तः, नोदयन्तः च उत्साहेन कोलाहलं कुर्वन्तः रावणसमीपं नीतवन्तः। इन्द्रजित् हनूमन्तं रावणसभायाम् उपस्थाप्य पश्यन्तु, एषः एव सः वानरः इति सभ्यान् रावणं च साभिमानम् उक्तवान्। मदगजः इव स्थितं किञ्चिदपि धैर्यच्युतिम् अननुभवन्तं हनूमन्तं दृष्ट्वा सभ्याः परस्परम् उक्तवन्तः, एषः बलशाली वानरः कस्य पक्षस्य स्यात्? किं निमित्तम् अत्र आगतवान् स्यात्? लङ्कायाम् एतस्य किं कार्यं स्यात्? अशोकवनस्य ध्वंसने किं कारणं स्यात्? एतादृशं सामर्थ्यातिशयम् एषः कथं प्राप्तवान् इति हनूमान् धैर्येण स्थित्वा रावणं सभ्यान् च उग्रदृष्ट्या दृष्टवान्। एषः रावणः दुष्टः चेदपि एतस्य राजगाम्भीर्यं तु अपूर्वम् एव इति आलोचितवान् सः। तावता रावणस्य आज्ञायाः अनुगुणं मन्त्रिषु अन्यतमः हनूमन्तं पृष्टवान्, अये वानर, भवान् किमर्थम् अत्र आगतवान्? कः भवन्तं प्रेषितवान् इति। अहं वानरराजस्य सुग्रीवस्य दूतः अस्मि। राजा सुग्रीवः एव मां प्रेषितवान् इति गाम्भीरस्वरेण उक्तवान् हनूमान्। तदा रावणः मन्त्रिणं प्रहस्तम् उक्तवान्, एषः अत्र किमर्थम् आगतः? एतेन अशोकवनस्य ध्वंसः किमर्थं कृतः? राक्षस्यः किमर्थं भायिताः? सैनिकैः सह युद्धं किमर्थं कृतम्? इत्यादीनि प्रश्नान् पृष्ट्वा विषयं जानातु इति अनुवर्तते।